देवीमाहात्म्यम् पदोनाम् अध्यायम् बालरे विद्युदिमिन्दुकिरीडां तुङ्गकुजं नयनत्रयुक्ता वरदां कुशपाशां भीतिकरां प्रभजे भुवनेशी ऋषिरुवाजा देव्या तत्र महासुरेन्द्रे सेन्द्रासुरावर्नि पुरोगमास्तां कात्यायनीं तुष्टुवरिष्टाभान् विकासि वक्तार्चविकासिदा देवि प्रपन्नार्तिहरे प्रसीद प्रसीदमादर्जगदोऽखिलस्य प्रसीदविश्वेशरिपाहिं त्वमीशीदेविचराचरस्य आधारभूता जगदस्त्वमेका महीस्वरूपेण यदस्तिदासि अवां स्वरूपस्तिदयादयैद आप्यायरे कृष्णमलङ्घ्यवीर्ये त्वं वैष्णवीशक्तिरनन्दवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देवि समस्तमेदत् तुं वै प्रसन्ना भुविमुक्तिहेतु विद्या समस्ता स वा देवि भेदा श्रियः समस्ता सकला जगत्सु त्वयै गया पूरिदमम्बयैदं काते स्तुति स्तम् देवी स्वर्गमुक्तिप्रदायिनी तुं का वा യാ ബുദ്ധിപേണ ജനസഹൃതി സംസ്ഥി സ്വർഗാവർഗേ ദീ നാരായണി നമോസ്തു കലാ കാഷ്ടാതിരുപേണ പരിണാമ പ്രദിന വിശ്വസോ വരതൗ ശക്തി നാരായണി നമോസ്തുമംഗളമംഗലേ शिवे सर्वार्थसाधिये शरण्येत्रं भगे गौरी नारायणि नमोऽस्तु ते सृष्टिस्थितिविनाशाना शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोस्तु दे शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोस्तु ते हंसयुक्तविमानस्थे ब्रह्माणि कौशाम्भक्षजिगे देवि नारायणि नमोस्तु दे त्रिशूलचन्द्राहिधरे महावृषभवाहिनि माहेश्वरीस्वरूपेण नारायणि नमोस्तु दे मयूरकुक्कुडवृदे महाशक्तिधरे अनघे कौमारीरूपसंस्थाने नारायणि नमोस्तुदे शङ्खचक्रगदाशामायुधे प्रसीदवैष्णवीरूपे नारायणि नमोस्तुदे गृहीतोग्रमहाचक्रे दंष्टोद्धृतवसुन्धरे वराहरूपिणीशिवे നാരായണി ായണി നമോസ്തു നൃസിംഹരുപേണോണ ഹു ദൈത്യാ ത്രൈലോക്യാണസഹിതേ നാരായണി നമോസ്തു കിരീടിന മഹാവജ്രേ സഹസ്രനയനജ്വലേ സഹസ്രനയജലേ വൃത്രപ്രാണഹരെ ചൈന്ദ്രാരായണി നമോസ്തു ശിവദൂതീസ്വേണ कद दैत्यमहाबले घोररूपे महारावे नारायणि नमोस्तुदे दं कराळवदने शिरोमालाविभूषणे चामुण्डे मुण्डमथने नारायणि नमोस्तुदे लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्टिसुधे धुवे महामाये नारायणि नमोस्तु दे मेधे सरस्वति वरे भूदिबाभ्रवि तामसि नियदे त्वं प्रसीदेशे नारायणि नमोस्तु दे सर्वस्वरूपे संवेशे सर्वशक्तिसमन्निदे नो देवि दुर्गे देवि नमोस्तु दे एदत्ते वदनं सौम्यं ോചനത്രയഭൂഷിതം പാദന കയനി നമോസ്തു ജ്വാകരാളമദ്യുഗ്രം അശേഷാസുരസൂദനം ത്രിശൂലം പാദനോ ഭീരേ ഭദ്രവാളി നമോസ്തു ഹിന്സ്തി ദൈത്യേജി സ്വനേന പൂരയാ ജഗൻ സാഖാ പാദനോ ദീ पावेभ्यो न सुदानि वा चर्चिदस्ते करुज्ज्वल शुभाय खड्गो भवतु चण्डिगे त्वां न गा वयम् रोगान शेषानवहंसि तुष्टा दुष्टादु सकलानभीष्टान् त्वामासीदानां न विबन्नराणाम् त्वामाश्रिता ह्याश्रदयां प्रयान्ति एतत्कृतं यत् कदनं त्वयाद्य धर्मद्विषां देवि महासुराणां रूपैरनेगै बहुधात्ममूर्तिं कृत्वाम्बिगेतत्प्रकरोति कान्या विद्यासु शास्त्रेषु विवेकदीपे काद्येषु वाक्येषु च मम त्वगर्तेऽधिमहान्धकारे विभ्रामयेते ददेव विश्वम् रक्षांसि यत्रो ग्रविशाच्च नागा यत्र रयो दशु यत्र दावानलो यत्र तदाधिमध्ये तत्र स्थिता त्वं परिभासि विश्वं विश्वेशरि त्वं परिभासि विश्वम् विश्वात्मिकाधारयसे विश्वं विश्वेशवन्द्या भवति भवन्ते विश्वासया ये त्वयि भक्तिनम्रा देवि प्रसीदपरिवालय नोरिभिरे नित्यं यथा सुरवधा सद्य पापानि सर्वजगदां प्रशमं नयाशु उत्पादपाकजनितां च महोपसर्गान् प्रणदानां प्रसीदत्वं देवि विश्वादिहारिणी त्रैलोक्यवासिना मेघे लोकानां वरदा भवा देव्युवाजा वरदाहं सुरगणा वरं यं मनसेच्छद तं प्रणध्वं प्रयच्छामि जगदामुपकारकं देवा सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यम् अस्मै द्वैरिविनाशनं देव्यो वैवस्वतन्तरे प्राप्ते अष्टाविंशति युगे शुम्भो निशुम्भश्चैवान्य उत्पत्स्ये महासुरौ नन्दगोपगृहे जादायशोदागर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरभ्यधिरौद्रेण रूपेण पृथिवीतले अवतीर्य हनिष्यामि वैप्रचित्तां च दानवान् भक्षयन्ध्याच्छदानुग्रान् वैप्रचित्तान् महासुरान् त्यक्ता भविष्यन्ति दाडिमी कुसुमोपमा ततो मां देवता स्वर्गे मर्त्यलोके च मानवा स्तुवन्दो व्याहरिष्यन्ति सददं त्यक्तदन्दिकां भूयच्च शतवार्षिक्याम् अनावृष्ट्यामनंभसि मुनिभिः संस्मृता भूमौ सम्भविष्याम योनिजा തത സതേന നേത്രണം നിരീക്ഷ കീർത്ത മനുജ തദാ തോഹമഹി ലോകം ഭരിഷ്യാമി ആത്മദ സമുഭവരിഷ്യമി സുരക്ഷവൃഷ്ടേ പ്രാണധാരകൈ ശാഗംഭരീതി तदा यास्याम्यहं भुवि तत्रैव च वधिष्यामि दुर्गमाख्यं महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनच्छाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षां शिवक्षयिष्यामि मुनीनं प्राणकारणात् तदा मां मुनयः सर्वे तोष्यन्त्या नम्रमूर्तया भीमादेवीति विख्यातम् तन्मे नाम भविष्यति यदा अरुणाख्यस्त्रैलोक्ये महाबाधाम् करिष्यति तदाहं भ्रामरं चूपम् कृत्वा मसङ्ख्येयषट्पदम् त्रैलोक्यस्य हितार्थाय वधिष्यामि महासुरम् भ्रामरीदि जमां लोक तदा तोष्यन्ति सर्वदा इत्थं यदा यदा बाधा दानगोधा भविष्यति तदा तदावतीर्याहं करिष्याम्यरि संक्षयम् इति ब्रह्माण्डपुराणे सावर्णिके मन्वन्दरदेवी माहात्म्ये ായണീ സ്തുതിർനാമ ഏകദ ഏകാദശോധ്യായ